श्रीलक्ष्मीनारायण स्तोत्र चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मं कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानो शुद्धाशये बिम्बितसुप्रकाशो चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पदसुखानन्दविदायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराशादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्काब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीहरिशरणाष्टकम् तेयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपेस्तु तैरपि विभासि यतस्त्वमेकस्तस्मात् त्वमेव शरणं मम शङ्खपाणि। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि। नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि।
पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि दुःखं जराननजं विविधाश्च रोगाः काकश्मशूकरजनिरनिरये च पातः तद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलेकवारं तं यच्छसीष निजकोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मं कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानो शुद्धाशये बिम्बितसुप्रकाशो चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविदायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराशादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतेभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्काब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं श्रीहरिशरणाष्टकम् तेयं वदन्ति शिवमेव हि केचिदन्ये
शक्तिं गणेशमपरे तु दिवाकरं वै रूपेस्तु तैरपि विभासि यतस्त्वमेकस्तस्मात् त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि दुःखं जराननजं विविधाश्च रोगाः काकश्वसूकरजनिरनिरये च पातः तद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलेकवारं तं यच्छसीष निजकोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापदमं कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युतप्रभाश्लिष्टघनोपमानो शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविदायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराशादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां
स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पद्मारिशङ्काब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं श्रीहरिशरणाष्टकम् तेयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपेस्तु तैरपि विभासि यतस्त्वमेकस् तस्मात् त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस् तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि दुरवासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि दुःखं जराननजं विविधाश्च रोगाः काकश्वसूकरजनिरनिरये च पातः तद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलेकवारं तं यच्छशीर्षनिजकोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापदमं कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे विद्युतप्रभाश्लिष्टघनोपमानो शुद्धाशये बिम्बितसुप्रकाशो चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविदायकाभ्यां
भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पंच विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराशादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्काब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं श्रीहरिशरणाष्टकम् तेयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपेस्तु तैरपि विभासि यतस्त्वमेकस्तस्मात् त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि दुःखं जराननजं विविधाश्च रोगाः काकश्मसूकरजनिरनिरये च पातः तद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलेकवारं तं यच्छशीर्षनिजकोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं
दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापदमौ कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपल वर्णं लक्ष्मीहरिं भजे विद्युतप्रभाश्लिष्टघनोपमानो शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविदायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराशादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतेभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्काब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं श्रीहरिशरणाष्टकम् तेयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपेस्तु तैरपि विभासि यतस्त्वमेकस्तस्मात् त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे
ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि। दुःखं जराननजं विविधाश्च रोगाः काकश्मसूकरजनिरनिरये च पातः तद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि। नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलेकवारं तं यच्छसि शनिजकोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि। वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि। चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापदम कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपल वर्णं लक्ष्मीहरिं भजे। विद्युतप्रभाश्लिष्टघनोपमानो शुद्धाशये बिम्बितसुप्रकाशो चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविदायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराशादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्काब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीहरिशरणाष्टकम् तेयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस्
तस्मात् त्वमेव शरणं मम शङ्खपाणि। नो सोदरो न जनको जननी न जाया, नैवात्मजो न च कुलं विपुलं बलं वा। सन्दृश्यते न किल कोऽपि सहायको मे, तस्मात् त्वमेव शरणं मम शङ्खपाणि। नोपासिता मदमपास्य मया महान्तस्, तीर्थानि चास्ति कधिया न हि सेवितानि। देवार्चनं च विधिवन्न कृतं कदापि, तस्मात् त्वमेव शरणं मम शङ्खपाणि। दुर्वासना मम सदा परिकर्षयन्ति, चित्तं शरीरमपि रोगगणा दहन्ति। सञ्जीवनं च परहस्तगतं सदैव, तस्मात् त्वमेव शरणं मम शङ्खपाणि। पूर्वं कृतानि दुरितानि मया तु यानि, स्मृत्वाखिलानि हृदयं परिकम्पते मे। ख्याता च ते पतितपावनता तु यस्मात्, तस्मात् त्वमेव शरणं मम शङ्खपाणि। दुःखं जराननजं विविधाश्च रोगाः, काकश्मशूकरजनिरनिरये च पातः। तद्विस्मृतेः फलमिदं विततं हि लोके, तस्मात् त्वमेव शरणं मम शङ्खपाणि। नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि, ब्रूयात्तवाहमिति यस्तु किलेकवारं। तं यच्छसीष निजकोकमिति व्रतं ते, तस्मात् त्वमेव शरणं मम शङ्खपाणि। वेदेषु धर्मवचनेषु तथा गमेषु, रामायणेऽपि च पुराणकदम्बके वा। सर्वत्र सर्वविधिना गदितस्त्वमेव, तस्मात् त्वमेव शरणं मम शङ्खपाणि। चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं, दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभम्। गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः, एकीभूतं वपुरवतुवः पीतकौशेयकान्तं। शङ्खचक्रगदापद्मं कुम्भादर्शाब्जपुस्तकं, बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानो, शुद्धाशये बिम्बितसुप्रकाशौ। चित्ते चिदाभौ कलयामि लक्ष्मी, नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थे मलयेश्वराभ्यां, शोकोरुदीनस्थितिनाशकाभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी, नारायणाभ्यां जगतः पितृभ्यां। सम्पत्सुखानन्दविदायकाभ्यां, भक्तावनानारतदीक्षिताभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी, नारायणाभ्यां जगतः पितृभ्यां। दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी, नारायणाभ्यां जगतः पितृभ्यां। क्षीराम्बुराशादिविराट् भवाभ्यां, नारं सदा पालयितुं पराभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी, नारायणाभ्यां जगतः पितृभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां, दययैव दूरीकृतदुर्गतिभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी, नारायणाभ्यां जगतः पितृभ्यां। भक्तव्रजाघोघविदारकाभ्यां, स्वीयाशयोद्भूतरजस्तमोभ्यां। नित्यं युवाभ्यां नतिरस्तु लक्ष्मी,
नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पद्मारिशङ्काब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रद प्राक्तन दंपतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत स्तोत्रं लक्ष्मी नारायणाष्टकम् एहि कामुस्मिक सुखं भुक्त्वा स लभते मृतं श्री हरिशरणाष्टकम् तेयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपेस्तु तैरपि विभासि यतस्त्वमेकस् तस्मात् त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस् तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि दुरवासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि दुःखं जराननजं विविधाश्च रोगाः काकश्मसूकरजनिरनिरये च पातः तद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलेकवारं तं यच्छसीष निजकोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापदमं कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युतप्रभाश्लिष्टघनोपमानो शुद्धाशये बिम्बितसुप्रकाशो चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविदायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी
नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पंच विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराशादि विराट भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्य दुःख स्थितिदारकाभ्यां दययैव दूरीकृत दुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्काब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं श्रीहरिशरणाष्टकम् तेयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपेस्तु तैरपि विभासि यतस्त्वमेकस्तस्मात् त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि दुरवासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणि दुःखं जराननजं विविधाश्च रोगाः काकश्वसूकरजनिरनिरये च पातः तद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलेकवारं तं यच्छशीर्षनिजकोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं
पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापदम कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपल वर्णं लक्ष्मीहरिं भजे विद्युतप्रभाश्लिष्टघनोपमानो शुद्धाशये बिम्बितसुप्रकाशो चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविदायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराशादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पद्मारिशङ्काब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं श्रीहरिशरणाष्टकम् तेयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस्तस्मात् त्वमेव शरणं मम शङ्खपाणि नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणि नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कधिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणि दुरवासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणि पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात्
तस्मात् त्वमेव शरणं मम शङ्खपाणि। दुःखं जराननजं विविधाश्च रोगाः काकश्वसूकरजनिरनिरगे च पातः तद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणि। नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलेकवारं तं यच्छशीर्षनिजकोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणि। वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणि।